Dissolve into Paramashiva. Let Paramashiva manifest now in all of us. Sit straight with the original verses, original words of Paramashiva. Understand Paramashiva himself uttered these words in Agama to describe himself. I am going to utter the original words of Paramashiva and invoke him.

वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नम कालाय नम कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अकोरेभ्योऽकोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्योः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो ॐ नित्यानन्द परमशिवोऽहम्